जगत्त्रयी जगन्मूर्तिः, जगत्त्रयी जगन्मूर्तिः त्रिमूर्तिरमृताश्रया विमानस्था विशोका च शोकनाशिन्यनाहता। हेमकुण्डलिनी काली पद्मवासा सनातनी सदा कीर्तिः सर्वभूतशया देवी सतां प्रिया। ब्रह्ममूर्तिकला चैव कृत्तिका कञ्जमालिनी व्योमकेशा। क्रियाशक्तिरिच्छाशक्तिपरागतिः क्षोभिका खण्डिका भेद्या भेदा भेदविवर्जिता। अभिन्ना भिन्नसंस्थाना अभिन्ना भिन्नसंस्थाना वशिनी वंशधारिणी गुह्यशक्तिर्गुह्य तत्त्वा सर्वदा सर्वतोमुखी। भगिनी च निराधारा निराहारा प्रकीर्तिता निरङ्कुशा पदोद्भूता चक्रहस्ता विशोधिका। स्त्रग्विणी पद्मसम्भेदकारिणी परिकीर्तिता परावर विधानज्ञा महापुरुष पूर्वजा। परावरज्ञा विद्या च विद्युज्जिह्वाजिताश्रया। विद्यामयी सहस्राक्षी सहस्रवदनात्मजा सहस्ररश्मिः सत्त्वस्था। महेश्वरपदाश्रया ज्वालिनी सन्मया व्याप्ता चिन्मया पद्मभेदिका महाश्रया महामन्त्रा महादेवमनोहरा महादेवमनोरमा व्योमलक्ष्मी सिंहरथा। चेकितानामितप्रभा विश्वेश्वरी भगवती सकला कालहारिणी। सर्ववेद्या सर्वभद्रा गुह्या गूढा गुहारिणी। प्रलया योगधात्री च गङ्गा विश्वेश्वरी तथा। कामदा कनका कान्ता कञ्जगर्भप्रभा तथा। पुण्यदा कालकेशा च भोक्त्री पुष्करिणी तथा। सुरेश्वरी भूतिदात्री भूतिभूषा प्रकीर्तिता पञ्चब्रह्मसमुत्पन्ना परमार्थार्थविग्रहा वर्णोदया भानुमूर्तिर्वाग्विज्ञेया मनोजवा मनोहरा महोरस्था तामसी वेदरूपिणी। तामसी वेदरूपिणी वेदशक्तिर्वेदमाता वेदविद्याप्रकाशिनी योगेश्वरेश्वरी माया महाशक्तिर्महामयी विश्वान्तस्था वियन्मूरिर्भार्गवी सुरसुन्दरी सुरभिर्नन्दिनी विद्यानन्दयोपतनोद्भवा भारती परमानन्दा परावर विभेदिका सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी अनन्तानन्दविभवा हृल्लेखा कनकप्रभा कूष्माण्डा धनरत्नाढ्या सुगन्धा गन्धदायिनी त्रिविक्रमपदोद्भूता। चतुरास्या शुभोदया सुदुर्लभा धनाध्यक्षा धन्या पिङ्गललोचना शान्ता प्रभास्वरूपा च पङ्कजायतलोचना इन्द्राक्षी हृदयान्तस्था शिवा माता च सत्क्रिया गिरिजा च सुगूढा च नित्यपुष्टा निरन्तरा दुर्गा कात्यायनी चण्डी चन्द्रिका कान्तविग्रहा हिरण्यावर्णा जगति जगद्यन्तप्रवर्तिका मन्दराद्रि निवासा च शारदा स्वर्णमालिका रत्नमाला रत्नगर्भा व्यष्टिर्विश्वप्रमाथिनी पद्मानन्दा पद्मनिभा नित्यपुष्टा कृतोद्भवा नारायणी दुष्टशिक्षा सूर्यमाता पुरुषप्रिया ब्रह्मेन्द्रभगिनी सत्या सत्यभाषा सुकोमला वामा च पञ्चतपसां वरदात्री प्रकीर्तिता वाच्यवर्णेश्वरी विद्या दुर्जया दुरतिक्रमा कालरात्रि महाविवेगा वीरभद्रप्रिया हिता भद्रकाली जगन्माता भक्तानां भद्रदायिनी कराला पिङ्गलाकारा कामधेत्री महामनाः यशस्विनी यशोदा च षडद्वपरिवर्तिका शङ्किनी पद्मिनी सङ्ख्या साङ्ख्ययोगप्रवर्तिका चैत्रादिर्वत्सरारूढा जगत्सम्पूरणीन्द्रजा शुम्भग्नि खेचराराध्या कम्बुग्रीवा बलीडिता खगारूढा महेश्वर्या सुपद्मनिलया तथा विरक्ता गरुडस्था च जगति हृद्गुहाश्रया शुम्भादिमथना भक्ता हृद्गह्वरनिवासिनी जगत्त्रयारिणी सिद्धसङ्कल्पा कामदा तथा सर्वविज्ञानदात्री चानल्पकल्मषहारिणी सकलोपनिषद्गम्या दुष्प्रेक्ष्म्यसत्तमा सद्भृता लोकसंव्याप्ता तुष्टिः पुष्टिः क्रियावती विश्वामरेश्वरी चैव भुक्तिमुक्तिप्रदायिनी शिवाधृता लोहिताक्षी सर्पमालाविभूषणा निरानन्दा त्रिशूलासिर्धनुर्बाणादिधारिणी अशेषध्येयमूर्तिश्च देवतानां च देवता वराम्बिका गिरेः पुत्री निशुम्भविनिपातिनी सुवर्णा स्वर्णलसितानन्तवर्णा सदाधृता शाङ्करी शान्तहृदया अहोरात्रविधायिका विश्वगोप्त्री गूढरूपा गुणपूर्णा च गार्ग्यज गौरी शाकम्भरी सत्य सन्ध्यात्रयी धृता सर्वपापविनिर्मुक्ता सर्वबन्धविवर्जिता साङ्ख्ययोगसमाख्याता अप्रमेया मुनीडिता विशुद्धसुकुलोद्भूता बिन्दुनादसमादृता शम्भुवामाङ्कगा चैव शशितुल्यविनिभानना वनमाला विराजन्ति अनन्तशयनाधृता नरनारायणोद्भूता नारसिंही प्रकीर्तिता दैत्यप्रमाथिनी शङ्खचक्रपद्मगदाधरा सङ्कर्षणसमुत्पन्ना अम्बिका सज्जनाश्रया सुवृता सुन्दरी चैव धर्मकामार्थदायिनी मोक्षदा भक्तिनिलया पुराणपुरुषाधृता महाविभूतिधाराध्या सरोजनिलया समा अष्टादश भुजानादि नीलोत्पलदलाक्षिणी सर्वशक्तिसमारूढा। धर्माधर्मविवर्जिता वैराग्यज्ञाननिरता निरालोका निरिन्द्रिया विचित्रगणाधारा शाश्वतस्थानवासिनी ज्ञानेश्वरी पीतचेला वेदवेदाङ्गपारगा मनस्विनी मन्युमाता महामन्युसमुद्भवा अमन्युरमृता स्वादा पुरन्दरपरिष्टुता अशौच्याभिन्नविषया हिरण्यरजतप्रिया हिरण्यजननी भीमा हेमाभरणभूषिता विभ्राजमाना दुर्ज्ञेया ज्योतिष्टोमफलप्रदा महानिद्रासमुत्पत्ति रनिद्रा सत्यदेवता दीर्घा ककुद्मिनी पिङ्गजटाधारा मनोज्ञधीः महाश्रया रमोत्पन्ना तमःपारे प्रतिष्ठिता त्रितत्त्वमाता त्रिविधा सुसूक्ष्मा पद्मसंशया शान्त्यातीतकलातीता विकाराश्वेतचेलिका चित्रमाया शिवज्ञाना स्वरूपा दैत्यमाथिनी काश्यपी कालसर्पा भवेणिका शास्त्रयोनिका त्रयीमूर्तिः क्रिया मूर्तिश्च चतुर्वर्गा च दर्शिनी नारायणी नरोत्पन्ना कौमुदी कान्तिधारिणी कौशिकी ललिता लीला परावरविभाविनी वरेण्याद्भुत महात्म्या वडना वामलोचना सुभद्रा चेतनाराध्या शान्तिदा शान्तिवर्धिनी जयादिशक्तिजननी शक्तिचक्रप्रवर्तिका त्रिशक्तिजननी जन्या षट्सूत्रपरिवर्णिता सुधौतकर्मणाराधा राध्या युगान्तदहनात्मिका सङ्कर्षिणी जगद्धात्रे कामयोनिः किरीटिनी ऐन्द्री त्रैलोक्यनमिता वैष्णवी परमेश्वरी प्रद्युम्नजननी बिम्बसमोष्ठी पद्मलोचना मदोत्कटा हंसगतिः प्रचण्डा चण्डविक्रमा वृषाधीशा परात्मा च विन्ध्या पर्वतवासिनी हिमवन्मेरुनिलया कैलासपुरवासिनी जाणूरहंत्री नीतिज्ञा कामरूपा त्रयीतनुः व्रतस्नाता धर्मशीला सिंहासननिवासिनी वीरभद्राधृता वीरा महाकालसमुद्भवा विद्याधरार्चिता सिद्धा साध्याराधितपादुका श्रद्धात्मिका पावनी च मोहिनी अचलात्मिका महाद्भुता वारिजाक्षी सिंहवाहनगामिनी मनीषिणी सुधावाणी वीणावादनतत्परा श्वेतवाहनी सेव्या च लसन्मतिररुन्धती हिरण्याक्षी तथा चैव महानन्दप्रदायिनी वसुप्रदा सुमाल्याप्ता कन्धरा पङ्कजानना परावरावरारोहा सहस्रनयनार्चिता श्रीरूपा श्रीमती श्रेष्ठा शिवनाम्नी शिवप्रिया श्रीप्रदा श्रितकल्याणा श्रीधरार्धशरीरिणी श्रीकलानन्तदृष्टिश्च हेक्षुद्राराति सूदनी रक्तबीजानि निहन्त्री च दैत्यसङ्गविमर्दिनी सिंहारूढा सिंहिकास्या दैत्यशोणितपायिनी सुकीर्तिसहिता छिन्नः संशया रसवेदिनी गुणाभिरामा नागारिवाहना निर्जरार्चिता नित्योदिता स्वयं ज्योतिः स्वर्णकाया प्रकीर्तिता वज्रदण्डाङ्किता चैव तथा मृतसञ्जीविनी वज्रच्छन्ना देवदेवी वरवज्रस्वविग्रह माङ्गल्या मङ्गलात्मा च मालिनी माल्यधारिणी गन्धर्वी तरुणी चान्द्री खड्गायुधधरा तथा सौदामिनी प्रजानन्दा तथा प्रोक्ता भृगुद्भवा एकानङ्गा च शास्त्रार्थकुशला धर्मचारिणी धर्मसर्वस्ववाह च धर्माधर्मविनिश्चया धर्मशक्तिर्धर्ममया धार्मिकानां शिवप्रदा विधर्मा विश्वधर्मज्ञा धर्मार्थान्तरविग्रह धर्मवर्ष्मा धर्मपूर्वा धर्मपारङ्गतान्तरा धर्मोपदेष्ट्री धर्मात्मा धर्मगम्या धराधरा कपालिनी शाकलिनी कलाकलितविग्रह सर्वशक्तिविमुक्ता च कर्णिकारधराक्षरा कंसप्राणहरा चैव युगधर्मधरा तथा युगप्रवर्तिका प्रोक्ता त्रिसन्ध्याध्येयविग्रह स्वर्गापवर्गदात्री च तथा प्रत्यक्षदेवता आदित्या दिव्यगन्धा च दिवाकर निभप्रभा पद्मासनगता प्रोक्ता खड्गबाणशरासना शिष्टा विशिष्टा शिष्टेष्टा शिष्टश्रेष्ठप्रपूजिता शतरूपा शतावर्ता विकता वितता रासमोदिनी सूर्येन्दुनेत्रा प्रद्युम्नजननी सुष्टुमायिनी सूर्यान्तरस्थिता चैव सत्प्रतिष्ठितविग्रह निवृत्ता प्रोच्यते ज्ञानपारगपर्वतात्मजा कात्यायिनी चण्डिका च चण्डी हैमवती तथा दाक्षायिणी सती चैव भवानी सर्वमङ्गला धूम्रलोचनधान्त्री च चण्डमुण्डनी विनाशिनी योगनिद्रा योगभद्रा समुद्रतनया तथा देवप्रियङ्करी शुद्धा भक्तभक्तिप्रवर्धिनी त्रिनेत्रा चन्द्रमुकुटा प्रथमार्चिता पादुका अर्जुनाभीष्टदात्री च पाण्डवप्रियकारिणी कुमारलालनासक्ता हरबाहूपधानिका विघ्नेशजननी भक्त विघ्नस्तोमप्रहारिणी। सुस्मितेन्दुमुखी नम्या जया प्रियसखी तथा अनादिनिधना श्रेष्ठा चित्रमाल्यानुलेपना कोटिचन्द्रप्रतीकाशा कूटजालप्रमाथिनी कृत्याप्रहारिणी चैव मारणोच्चाटनी तथा सुरासुरप्रवन्द्याङ्घ्रिर्मोहघ्नी ज्ञानदायिनी षड्वैरि निग्रहकरी वैरि विद्राविणी तथा। भूतसेव्या भूतदात्री भूतपीडा विमर्दिका नारदस्तुतचारित्रा वरदेशा वरप्रदा। वासुदेवस्तुता चैव कामदा सोमशेखरा दिक्पालसेविता भूया भामिनी भावदायिनी स्त्रीसौभाग्यप्रदात्री च भोगदा रोगनाशिनी। व्योमगा भूमिगा चैव मुनिपूज्यपदाम्बुजा वनदुर्गा च दुर्बोधा महादुर्गप्रकीर्तिता। फलश्रुतिः। इतीदं कीर्तिदं भद्र दुर्गानामसहस्रकं त्रिसन्ध्यं यः पठेन्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। ग्रहभूतपिशाचादिपीडा नश्यत्य संशयं बालग्रहादिपीडायाः शान्तिर्भवति। मारिकादिमहारोगे पठतां सौख्यदं नृणां व्यवहारे च जयदं शत्रुबाधानिवारकम्। दम्पत्योः कलहे प्राप्ते मितः प्रेमाभिवर्धकम् आयुरारोग्यदम्। सर्वसम्पत्प्रदायकं विद्याभिवर्धकं नित्यं पठतामर्थसाधकं शुभदं शुभकार्येषु पठतां शृणुतामपि यः पूजयति दुर्गां तां दुर्गानामसहस्रकैः पुष्टैः कुङ्कुमसम्मिश्रैः स तु यक्षाङ्क्षते हृदि तत्सर्वं समवाप्नोति नास्ति नास्त्यत्र संशयः। यन्मुखे ध्रियते नित्यं दुर्गानामसहस्रकम्। किं तस्येतरमन्त्रौघैः कार्यं धन्यतमस्य हि दुर्गानामसहस्रस्य पुस्तकं यद्गृहे भवेत् न तत्र ग्रहभूतादिबाधा स्यान्मङ्गलास्पदे तद्गृहं पुण्यदं क्षेत्रं देवी सान्निध्यकारकम्। एतस्य स्तोत्रमुखस्य पाठकः श्रेष्ठमन्त्रवित्। देवतायाः प्रसादेन सर्वपूज्यसुखी भवेत्। इत्येतन्नगराजेन कीर्तितं मुनिसत्तमा गुह्याद्गुह्यतरं स्तोत्रं त्वयि स्नेहात् प्रकीर्तितं भक्ताय श्रद्धाधानाय। भक्ताय श्रद्दधानाय केवलं कीर्त्यतामिदं हृदि धारय नित्यं त्वं देव्यनुग्रहसाधकम्। इति श्रीस्कान्दपुराणे स्कन्दनारदसंवादे दुर्गासहस्रनामस्तोत्रं सम्पूर्णं। सन्मङ्गलानि भवन्तु।